एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। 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 एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्।
एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्।
एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्।
एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्।
एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्।
एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्।
एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्।
एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्।
एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्।
एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्।
एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्।
एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्।
एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्।
एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्।
एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्।
एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्।
एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्।
एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्।
एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्।
एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्।
एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्। एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्।
एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम् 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 एकदन्तमहाकायं लम्बोदरं गजाननं विघ्ननाशङ्करदेवं हेरम्बं प्रणमाम्यहम्